श्रीगणेशाय नमः। अथ श्रीयमस्तोत्रम्। श्रीनारायण उवाच। हरेरुत्कीर्तनं श्रुत्वा सावित्रीयमवक्रतः साश्रुनेत्राशु पुलका यमं पुनरुवाच सा। सावित्र्युवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोतॄणां च वक्तॄणां च जन्ममृत्युजराहरं दानां च व्रतानां च सिद्धीनां तपसां परं योगानां च वेदानां सेवनं कीर्तनं हरेः मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मां बलां तात वद वेदविदां वरः। शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभविपाकं च तन्मे व्याख्यातुमर्हसि। इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयमसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणो वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने। यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं काव्यव्यूहेन निश्चितं। यमदेवाय नमः। अथ श्री यमुना कवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभागो धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां
चतुष्पदार्थदं साक्षात् शृणु राजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी। कृष्णवामांससम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धरां च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं 10 वारं पठेद् भक्त्या निर्धनो धनवान् भवेत्। त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः। सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः। 10,000 नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयम यमुना देव्यार्पणमस्तु। अथ श्रीयम स्तोत्रम्। श्रीनारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्रतः साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा। सावित्र्युवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोतॄणां च वक्तॄणां च जन्ममृत्युजराहरं। दानां च व्रतानां च सिद्धीनां तपसां परं योगानां च वेदानां सेवनं कीर्तनं हरेः। मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मां बलां तात वद वेदविदां वरः। शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभविपाकं च तन्मे व्याख्यातुमर्हसि। इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयमसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु
यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परम् कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणो वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं काव्यव्यूहेन निश्चितं यमदेवाय नमः। अथ श्री यमुना कवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभागो धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणु राजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी। कृष्णवामांससम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धरां च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद्भक्त्या निर्धनो धनवान् भवेत्। त्रिभिर्मासैः पठेद्धीमान् ब्रह्मचारी मितासनः।
सर्वराज्याधिपत्यञ्च प्राप्यते नात्र संशयः। दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयम यमुनादेव्यार्पणमस्तु। अथ श्रीयम स्तोत्रम्। श्रीनारायण उवाच। हरेरुत्कीर्तनं श्रुत्वा सावित्रीयमवक्रतः साश्रुनेत्राशु पुलका यमं पुनरुवाच सा। सावित्र्युवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोतॄणां च वक्तॄणां च जन्ममृत्युजराहरं दानां च व्रतानां च सिद्धीनां तपसां परं योगानां च वेदानां सेवनं कीर्तनं हरेः। मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मां बलां तात वद वेदविदां वरः। शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभविपाकं च तन्मे व्याख्यातुमर्हसि। इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयमसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां। विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणो वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने। यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं
काव्यव्यूहेन निश्चितं यमदेवाय नमः। अथ श्री यमुना कवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभागो धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणु राजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलीक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी। कृष्णवामांससम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धरां च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत्। त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मितासनः। सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः। दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयम यमुना देव्यार्पणमस्तु। अथ श्रीयम स्तोत्रम्। श्रीनारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्रतः साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा। सावित्र्युवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोतॄणां च वक्तॄणां च जन्ममृत्युजराहरं दानां च व्रतानां च सिद्धीनां तपसां परं योगानां च वेदानां सेवनं कीर्तनं हरेः। मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मां बलां तात वद वेदविदां वरः। शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभविपाकं च तन्मे व्याख्यातुमर्हसि।
इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयमसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणो वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं काव्यव्यूहेन निश्चितं यमदेवाय नमः। अथ श्री यमुना कवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभागो धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणु राजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी। कृष्णवामांससम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धरां च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु
पादौ पापप्रहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं 10 वारं पठेद् भक्त्या निर्धनो धनवान् भवेत्। त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यञ्च प्राप्यते नात्र संशयः। 10,000 नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयम यमुना देव्यार्पणमस्तु। अथ श्रीयम स्तोत्रम्। श्रीनारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्रतः साश्रुनेत्राशु पुलका यमं पुनरुवाच सा। सावित्र्युवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोतॄणां च वक्तॄणां च जन्ममृत्युजराहरं दानां च व्रतानां च सिद्धीनां तपसां परं योगानां च वेदानां सेवनं कीर्तनं हरेः। मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मां बलां तात वद वेदविदां वरः। शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभविपाकं च तन्मे व्याख्यातुमर्हसि। इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयमसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां। विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणो वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री
प्रणनाम यमं मुने यमस्तां विष्णुभजनं कर्मपाकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठेत् नित्यं भक्त्या च नारदो यमः करोति तं शुद्धं काव्यव्यूहेन निश्चितं यमदेवाय नमः। अथ श्री यमुना कवचम् मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभागो धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणु राजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी। कृष्णवामांससम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धरां च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद् भक्त्या निर्धनो धनवान् भवेत्। त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः। दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयम यमुनादेव्यार्पणमस्तु। अथ श्रीयम स्तोत्रम्। श्रीनारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्रतः साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा। सावित्र्युवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोतॄणां च वक्तॄणां च जन्ममृत्युजराहरं दानां च व्रतानां च सिद्धीनां तपसां परं योगानां च वेदानां सेवनं कीर्तनं हरेः मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा
श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं। मूढां मां बलां तात वद वेदविदां वरः। शुभकर्म विपाकं च श्रुतं नृणां मनोहरम्। कर्माशुभविपाकं च तन्मे व्याख्यातुमर्हसि। इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा। धर्मान् संयमसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः। अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परम्। कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे। नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां। विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम्। अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः। जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणो वंशे ज्वलन्तं ब्रह्म तेजसा। यो ध्यायति परं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने। यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत्। यमात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्त्या च नारद। यमः करोति तं शुद्धं काव्यव्यूहेन निश्चितं। यमदेवाय नमः। अथ श्री यमुना कवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं। देहि मह्यं महाभागो धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां। चतुष्पदार्थदं साक्षात् शृणु राजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां। रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने। कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा। श्यामा भ्रूभङ्गदेशं च नासिकां नाकवासिनी। कपोलौ पातु मे साक्षात् परमानन्दरूपिणी। कृष्णवामांससम्भूता पातु कर्णद्वयं मम। अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका।
यमश्वशाकन्धरां च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं। श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी। गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं। 10 वारं पठेद् भक्त्या निर्धनो धनवान् भवेत्। त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः। सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः। 10,000 नित्यं त्रिमासावधिभक्तितः। यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयम यमुनादेव्यार्पणमस्तु। अथ श्रीयम स्तोत्रम्। श्रीनारायण उवाच। हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्रतः साश्रुनेत्राशु पुलका यमं पुनरुवाच सा। सावित्र्युवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं। श्रोतॄणां च वक्तॄणां च जन्ममृत्युजराहरं। दानां च व्रतानां च सिद्धीनां तपसां परं। योगानां च वेदानां सेवनं कीर्तनं हरेः। मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा। श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं। मूढां मां बलां तात वद वेदविदां वरः। शुभकर्म विपाकं च श्रुतं नृणां मनोहरं। कर्माशुभविपाकं च तन्मे व्याख्यातुमर्हसि। इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च। सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा। धर्मान् संयमसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः। अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं। कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे। नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां। विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम्। अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः। जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्।
स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणो वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने। यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं काव्यव्यूहेन निश्चितं। यमदेवाय नमः। अथ श्री यमुना कवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभागो धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणु राजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा। श्यामा भ्रूभङ्गदेशं च नासिकां नाकवासिनी। कपोलौ पातु मे साक्षात् परमानन्दरूपिणी। कृष्णवामांससम्भूता पातु कर्णद्वयं मम। अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका। यमश्वसा कन्धरां च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं। श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी। गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं 10 वारं पठेद् भक्त्या निर्धनो धनवान् भवेत्। त्रिभिर्मासैः पठेद् धीमान् ब्रह्मचारी मिताशनः। सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः। 10,000 नित्यं त्रिमासावधिभक्तितः। यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। श्रीयम यमुना देव्यार्पणमस्तु। अथ श्रीयम स्तोत्रम्। श्रीनारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्रतः साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा। सावित्र्युवाच
हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोतॄणां च वक्तॄणां च जन्ममृत्युजराहरं दानां च व्रतानां च सिद्धीनां तपसां परं योगानां च वेदानां सेवनं कीर्तनं हरेः मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मां बलां तात वद वेदविदां वरः शुभकर्म विपाकं च श्रुतं नृणां मनोहरं कर्माशुभविपाकं च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजं च वेदोक्तेन स्तवेन च सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयमसुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम् यज्जन्म ब्रह्मणो वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म ब्रह्मवंशं नमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्तां विष्णुभजनं कर्मपाकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं काव्यव्यूहेन निश्चितं यमदेवाय नमः। अथ श्री यमुना कवचम् मान्धातोवाच यमुनायाः कृष्णराज्ञः कवचं सर्वतोमलं देहि मह्यं महाभागो धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणु राजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने
कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशं च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवामांससम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धरां च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनी मे भुजद्वयं श्रोणीतटं च शुश्रोणी कटिं मे चारुदर्शना ऊरुद्वयं तु रम्भोरुर्जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं दशवारं पठेद्भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद्धीमान् ब्रह्मचारी मितासनः सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः दशोत्तरशतं नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम् श्रीयम यमुना देव्यार्पणमस्तु।